कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अस्तु, नमो नमः। मम नाम बलराम मंडल। मम अनुक्रमाङ्कः भवति 10। अहं केन्द्रीय संस्कृत विश्वविद्यालये श्री रणवीर परिसरे शिक्षाशास्त्र विद्याशाखायाः प्रथमवर्षे प्रथमसत्रार्धे पठनम् अस्मि। साम्प्रतिक अस्माकं केन्द्रीय संस्कृत विश्वविद्यालये शिक्षाशास्त्र विद्याशाखायाः यः पाठ्यक्रमः वर्तते ता पाठ्यक्रमे पञ्चमपत्रः आसीत् शैक्षिक प्रबन्धनम्। प्रबन्धनम् इत्युक्ते मैनेजमेंट। अस्मिन् विषये चतुर्थ अन्विति भवति भौतिक संसाधनम्। तन्मध्ये एकं बिन्दुः अस्ति पुस्तकालय। इदानीम् अहम् अस्मिन् विषये किञ्चित् वक्तुम् इच्छामि। मम मार्गदर्शकः वर्तते डॉक्टर खेमनारायण रेग्मी। अस्तु, तर्हि किं नाम संसाधनम्? संसाधनं यत् माध्यमेन कार्यं कुशल तथा सुचारुरूपेण भवति स एव संसाधनम् इति कथयति। अत्र तामध्ये किं भौतिक संसाधनं? साधारणतः संसाधनं द्विविध: मानव संसाधनं, भौतिक संसाधनं। भौतिक संसाधनम् इत्युक्ते कोऽपि कार्य सुचारुरूपेण सञ्चालयितुं याः उपकरणाः सन्ति ताः भौतिक संसाधनम् इति उच्यते। तर्हि शिक्षाक्षेत्रे भौतिक संसाधनम् इति किम्? शिक्षाक्षेत्रे भौतिक संसाधनम् इत्युक्ते शिक्षाक्षेत्रे शिक्षक कर्मचारिणश्च व्यतीतः याः उपकरणाः सन्ति ता शैक्षिक भौतिक संसाधनम् इति उच्यते। उदाहरणस्वरूप शैक्षिक भवनं, कक्षा, पुस्तकालय, स्वल्पाहार केन्द्रं, प्रशासन भवनम्, एतत् सर्वं भौतिक संसाधनं भवति। इदानीं पुस्तकालय इति किम्? पुस्तकालय शैक्षिक भवनस्य हृदयसदृशः भवति। तन्मध्ये पुस्तकः हृदयः भवति। पुस्तकालय छात्राणां कृते बहु उपयोगः भवति। पुस्तकालये न केवलं ज्ञानार्जनार्थं छात्राः गच्छन्ति, अपि तु मनोरञ्जनकरणाय अपि गच्छन्ति। पुस्तकालय अस्माकं ज्ञानवर्धने बहु सहायक भौतिक संसाधनं भवति। पुस्तकालये गत्वा छात्राः स्वाध्यायं करोति। स्व अध्ययनमाध्यमेन छात्राणां विकासः भवति। समग्र शैक्षिक संसाधनानां मध्ये पुस्तकालय एकम् एवं संसाधनं भवति यत्र पठनाय अनुकूल वातावरणः सदा सर्वदा एव तिष्ठन्ति। अतः पुस्तकालय शैक्षिक क्षेत्रे बहु महत्वपूर्ण संसाधनं भवति। इदानीम् अहम् अस्मिन् पुस्तकालयस्य केचन महत्त्वं विषये चर्चा कुर्मः। पुस्तकालय एतत् पुस्तकालयमाध्यमेन छात्राणां विकासः भवति, स्वाध्याय प्रवृत्तिः भवति, स्वगुणानां प्रवृत्तिः भवति, मौनवाचनस्य विकासः अपि भवति। एतेषां केचन विकासः भवितुम् अर्हन्ति। पुनश्च पुस्तकालयस्य प्रकाराः अपि सन्ति। येन प्रकारेण
प्रशासनिक पुस्तकालय, सरकारी पुस्तकालय, शैक्षिक पुस्तकालय, वैयक्तिक पुस्तकालय एवं प्रकारेण बहु पुस्तकालयः अपि सन्ति। तर्हि अत्र ज्ञायते पुस्तकालयः बहु महत्त्वपूर्णसंसाधनमस्ति। एतद्विना शैक्षिकसंस्था हृदयसदृशः भवितुम् अर्हन्ति। अस्तु, तर्हि इदानीम् एतावत्पर्यन्तं विरमामि। धन्यवादः। पुनर्मिलामः।